अष्टदारित्र्य सवन्यै नमः ओम शिवाजै नमः ओम संकल्पै नमः ओम बालाजै नमः ओम भवान्यै नमः नारायणपरिमलमन्त्रपुष्पाणि समर्पयामि हरिः ओम योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति सन्त्रमावां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति जय वेद योगायनं वेद आयनवान् भवति धर्महेशाय विद्महे वाक्युसुताय धीमहि तन्नः शिवः प्रचोदयात् गणाम्बिकाय विद्महे महादेवाय धीमहि तन्नो प्रचोदयात् हरिः ओम अस्य देवदेवस्य अखिलाण्डकोटि ब्रह्माण्डनायक पश्चिमदिक्भागे सुरपुट्टि विरुदलयपति पार्वती परमेश्वर स्वामिनः सर्वमङ्गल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 मङ्